प्रणमामि महोदयाः। भवान् तु परह्यः नासीत्। सम्प्रति मार्गे आसं ग्रामं प्रति आगतो अस्मि। अत एव मार्गे ध्वनिसमस्या नेट्वर्क् कार्यं न कुर्वन् आसीत्। अत एव अहं तत्र योजनं कुर्वन् आसं, परन्तु न भवतः सम्प्रत्यपि ध्वनिः सम्यक् नास्ति। अधुना गच्छामि उपरि, अत्र छाती उपरि रैल् भवतु। शनैः शनैः जनानां संख्या क्षीयमाणा अस्ति। यदि एतादृशी स्थितिः भविष्यति तर्हि काठिन्यं भविष्यति। प्रणमामि महोदय। प्रणामः। भवतु आरम्भः भवेत्। आं महोदय, प्रार्थयामि इदानीम्। अद्य साहित्यशास्त्रस्य अस्मिन् दशरूपकरहस्योद्घाटनवर्गे भवतां सर्वेषां गुरूणां ज्येष्ठानां च नमस्कारः। पुनः अद्य गणेशचतुर्थी अस्ति, तर्हि गणेशचतुर्थ्याः अपि सर्वेषां शुभं भूयात् इति। पुनः अस्य दशरूपकरहस्योद्घाटनवर्गस्य प्रारम्भे अहम् अद्यतनं मङ्गलाचरणं कर्तुं श्रीमतीः मधुलिका वर्मा महोदयाः सादरं प्रार्थयामि। एताः महोदयाः पूर्वं रांची विश्वविद्यालय रांच्यां संस्कृतविभागे विभागाध्यक्षाः आसन्। पुनः इदानीम् एताः महोदयाः तत्रैव संस्कृतविभागे एव संस्कृतप्राध्यापिकारूपेण सन्ति। इदानीम् अहं महोदयाः मङ्गलाचरणार्थं सादरं प्रार्थयामि। महोदयाः। सर्वेभ्यो नमो नमः। अद्य गणेश चतुर्थी अस्ति, अतएव गणेश वंदनां करोमि। अजं निर्विकल्पं निराकामएकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। परब्रह्मरूपं गणेशं भजेम। हरि ओम्। आम्, धन्यवादाः महोदयाः, बहुशः धन्यवादाः मङ्गलाचरणार्थम्। इदानीं
अद्यतन व्याख्यानस्कृते अहम् आचार्यान् महोदयान् सादरं प्रार्थयामि महोदयाः। धन्यवादः। सम्यक् रूपेण मङ्गलाचरणं जातं, प्रासङ्गिकमपि आसीत्। यतोहि अद्य गणेश चतुर्थी अस्ति। वस्तुतः गणेश चतुर्थी पूर्वमपि भवति स्म एव, परन्तु अस्य विस्तरेण आयोजनं यः कृतवान् अस्ति सः अस्ति बाल गंगाधर तिलक महोदय। स एव महाराष्ट्रे पूनायां विशेषरूपेण गणेश चतुर्थ्याः आरम्भं कृतवान्। अधुना तु एतादृशी स्थितिः अस्ति यत् सम्पूर्णे महाराष्ट्रे न केवलम् अपितु सम्पूर्णे भारते शनैः शनैः गणेश चतुर्थ्याः आयोजनं जायमानमस्ति। एकवारम् अहं गणेश चतुर्थी दिवसे पूना नगरे आसम्। ततः एका पत्रिका प्रकाशिता भवति, शारदा इति संस्कृत पत्रिका अस्ति। शारदा बहु प्राचीना एषा पत्रिका। तस्याः सम्पादकः आसीत् गाडगिल महोदय। सः अधुना दिवङ्गतः। स एव पूना नगरस्य गणेश चतुर्थी उत्सवस्य अध्यक्षः आसीत्। स एव अस्मान् नीत्वा भ्रमणं कृतवान्। तस्मिन् दिवसे अर्थात् गणेश चतुर्थी दिवसे रात्रौ प्रायः सर्वेपि जनाः स्वगृहेषु तालकं कृत्वा भ्रमणं कुर्वन्ति। यथा अस्माकं रांची इत्यादि स्थानेषु तत्र दुर्गा पूजावसरे यथा जनाः भ्रमणं कुर्वन्ति तथैव तत्रापि जायते। गणेश चतुर्थीतः पुनश्च अनंत चतुर्दशी पर्यन्तम् एषः विशेषः कार्यक्रमः आयोज्यते। इत्थमेव अनंत चतुर्दशी इत्यस्य चर्चा आगता। अनंत चतुर्दशी उत्सवः इंदौर नगरे विशेषरूपेण भवति। एकवारम् अहं तत्रापि इंदौर नगरे अपि अनंत चतुर्दशी दिवसे आसम्। तत्रापि इत्थमेव बहु विस्तरेण कार्यक्रमः आयोज्यते। भवतु इदं किञ्चित् रूपकम् अभवत्। अधुना दशरूपक विषये अहम् अधुनैव दृष्टवान् यत् 37 कारिका पर्यन्तम् अस्माकं जातमासीत्। अधुना 37 कारिका अत्र अस्ति। यतोहि मध्ये विरामः जातः आसीत्, अतः एव मया चिन्तितं यत् कति पर्यन्तं जातमासीत्। अधुना मया दृष्टं यत् 37तः भवेत्। अत्र अस्ति वाच्या प्रकरणादिभ्यो बुद्धिस्था वा यथा क्रिया वाक्यार्थः कारकैर्युक्ता स्थायी भावस्तथेतरै।
सम्प्रति रसविषये प्रकरणम् अस्ति। रसस्य प्रतीतिः कथं भवति एतस्मिन्नेव विषये अत्र विवेचनम् अस्ति। वस्तुतः अस्ति किं यत् धनञ्जयः तस्य अनुजः यः अवलोकटीकां लिखितवान् अस्ति धनिकः, द्वावपि मीमांसकौ आस्तां। पुनश्च यथा भट्टलोल्लटः उत्पत्तिवादं स्थापितवान् अस्ति तथैव धनञ्जयः अपि धनिकः अपि ध्वनिमतं न स्वीकरोति। तत्र तात्पर्यावृत्त्या एव ज्ञानं जायते। ध्वनि इत्यत्र किं भवति? ध्वनिकाव्ये वस्तुतः भवति किं तत्र उच्यते ध्वनिकाव्यं, परन्तु तत्र रसस्यैव वैशिष्ट्यं भवति। ध्वनिकाव्यस्य भेदत्रयं भवति। वस्तुध्वनि, अलङ्कारध्वनि, रसध्वनिश्च। परन्तु ध्वनौ अपि रसध्वनिः एव प्रधानतया भवति। अतः ध्वनिं वयं कथयामः अथवा रसं कथयामः, प्रायः एका एव वार्ता अस्ति। परन्तु तत्र ध्वनिवादिनः एते ये सन्ति ते व्यञ्जनाव्यापारेण, तत्र ध्वनिः अपि व्यञ्जनया एव ज्ञायते। परन्तु धनञ्जयः यः अस्ति सः कथयति यत् व्यञ्जना अत्र आवश्यकी नास्ति। रसस्य ज्ञानार्थं व्यञ्जनायाः आवश्यकता नास्ति, अपितु वाक्यार्थद्वारा साक्षात् ज्ञानं भविष्यति। एतदर्थमेव अत्र एषा कारिका दत्ता अस्ति। उपरि नान्दी टीकायां लिखितमस्ति, यहाँ तक धनिक ने ध्वनिमत की स्थापना की है, अब आगे उसका खंडन करके तात्पर्य मत की स्थापना करेंगे। वस्तुतः धनञ्जयस्य यद्दश रूपकम् अस्ति तस्यैव वाचनं कुर्मः। मध्ये धनिकः तु अवलोके बहु विस्तरेण व्याख्यानं कृतवान् अस्ति। तं यदि स्वीकुर्मः तर्हि बहु समयस्य अपेक्षा भविष्यति। तर्हि धनिकः यः अस्ति सः अधुना पर्यन्तं विस्तरेण ध्वनिमतस्य खण्डनं कृत्वा प्रतिपादयति यत् तात्पर्यावृत्त्या एव रसस्य प्रतीतिः भवितुमर्हति। एतस्मिन् विषये एव धनञ्जयस्य कारिका अस्ति। सः कथयति, वाच्या प्रकरणादिभ्यो बुद्धिस्था वा यथा क्रिया वाक्यार्थः कारकैर्युक्ता स्थायी भावस्तथेतरे। वाच्या प्रकरणादिभ्यो बुद्धिस्था वा यथा क्रिया वाक्यार्थः कारकैर्युक्ता। ऐसा एव अंशः पूर्वं द्रष्टव्यः। वाक्यार्थः कारकैर्युक्ता। किं नाम वाक्यं? तत्र सार्थक शब्दानां यदा समन्वयः भवति तदा वाक्यं। तर्हि वाक्ये भवति किं? कारकैः युक्तता भवति। कारकाणि षट् भवन्ति। तर्हि सामान्यतया किं भवति? एकं कारकपदं भवेत्, एकं क्रियापदं च भवेत्।
कस्मिन्नपि वाक्ये किमपि एकम् एव क्रियापदं भवति। पुनश्च कारकाणि बहूनि भवन्ति अथवा एकमपि भवितुमर्हति। अतएव कारकं क्रिया च। कारक विषये व्याकरण शास्त्रे उक्तमस्ति यत् कारकं किं भवति। कारकं भवति सिद्धपदं, क्रिया च भवति साध्यपदम्। कारकं सिद्धपदं, पुनश्च क्रिया साध्यं भवति। यत् करणीयं भवति, गच्छति पठति इत्यादि रूपेण, कः गच्छति पठति इत्यादि रूपेण यह कारकः भवति कर्ता। राम गच्छति पठति इत्यादि रूपेण। तर्हि पठति इत्यादिकं तु साध्यमस्ति। कारक रूपेण यः कर्ता अस्ति सः तु सिद्धः, स एव तु पठनं गमनम् इत्यादिकं करिष्यति। अतः एव कारकपदं सिद्धपदं कथ्यते, क्रियापदं च साध्यपदम् उच्यते। तस्य साध्यता भवति। तर्हि इदमेव वाक्ये इत्थमेव ज्ञानं भवति। तर्हि वाक्यार्थः कारकैर्युक्ता वाक्यार्थः वाच्या प्रकरणादिभ्यो बुद्धिस्था वा यथा क्रिया। अत्र उच्यते यत् कारकैर्युक्ता क्रिया वाच्या भवति। क्रियापदं वाच्यं जायते कारकेन युक्तं भूत्वा। तर्हि अनेन प्रकारेण वाक्यस्य अर्थः भवति। अत्रैव इदमपि उक्तमस्ति यत् प्रकरणादिभ्यो बुद्धिस्था वा यथा क्रिया, अथवा प्रकरण माध्यमेनापि बुद्धिस्था क्रिया आगच्छति। अर्थात यदा कदापि वयं क्रियायाः प्रयोगं न कुर्मः, परन्तु बुद्धौ सः विषयः भवति। अनेनापि वाक्यस्य अर्थः ज्ञातुं शक्यते। यथा उदाहरणं पश्यामः, वयं कथयामः जलम् आनय। तर्हि जलम् इति कारकपदम्, आनय इति क्रियापदम्। अधुना यदि वयं कथयामः जलम्, केवलं जलम् अस्माभिः उक्तं, तेनापि यं प्रति वयं कथयामः सः तस्य बुद्धौ एषः विषयः आगच्छति यत् महोदयः जलं स्वीकर्तुम् इच्छति, अतएव जलस्य आनयनं करोति। तर्हि तत्र आनय इति पदस्य व्यवहारः नास्ति, परन्तु प्रकरण दृष्ट्या बुद्धौ विद्यमानतया क्रिया वाक्यार्थं स्थापयति, वाक्यार्थं प्रतिपादयति। तर्हि अनेन प्रकारेण प्रकारद्वयेन वाक्ये अर्थस्य प्रतीतिः जायते। यदि कोऽपि बहिष्टात् आगच्छति, घण्टिका नादः भवति,
कोऽपि अत्र उपविष्टः अस्ति तं प्रति वा अहं कथयामि द्वारम् अर्थात् द्वारम् उद्घाटय, तर्हि उद्घाटय इति कथनस्य आवश्यकता न भवति। तर्हि इत्थम् अत्र प्रकरणादिभ्यो बुद्धिस्था क्रिया वाक्यार्थस्य प्रतिपादनं कारयति। तथैव अत्र अस्ति किं स्थायी भावस्तथेतरः, अन्य इतरतया अन्यतया स्थायी भावः अपि तथैव रसं ज्ञापयति। स्थायी भावे अपि सर्वत्र स्थायी भावस्य उल्लेखः भवेत् न भवेत्, परन्तु विभावादिकं सर्वं यदि तत्र अस्ति तर्हि तेनापि वयं रसस्य प्रतीतिं कुर्मः। इत्थम् उदाहरणरूपेण अत्र वाक्यार्थस्य विवेचनं कृतमस्ति। अत्र अस्ति नन्दिटीका या अस्ति रामजी उपाध्याय से, तत्र सः लिखति वाक्य की दो स्थितियां देखी जाती है। एक वह जिसमें क्रिया और कारक दोनों उपस्थित रहते हैं, जैसे जलम देहि। दूसरी स्थिति वह हो सकती है जिसमें क्रिया अनुक्त हो, क्रिया या उल्लेख न जायते और प्रकरणवश उसे बुद्धि में लाकर वाक्यार्थ बोध हो। जैसे जलम कहने पर प्रकरणवश देहि क्रिया बुद्धिस्थ होकर वाक्यार्थ पूरा करती है। अत्र देहि इति क्रियायाः उल्लेखः न क्रियते, तथापि अत्र मत्सम्मुखम् एका उपविष्टा अस्ति या एमए कक्षायां पठति, ताम् अहं संकेतरूपेण कथयामि, अर्थात व्यजनं चालय। तर्हि तत्र व्यजनं केवलं कथयामि, चालय इत्यस्य उल्लेखं न करोमि, परन्तु सा चालयति। इत्थं बुद्धिस्था या क्रिया भवति तया अपि वाक्यार्थः जायते, तेन तात्पर्यबोधः भवति। उसी प्रकार स्थायी भाव भी कहीं वाच्य हो सकता है, जैसे दुष्यन्तस्य शकुन्तलायां रतिः। अत्र रति शब्दस्य उल्लेख साक्षात् अस्ति। कहे तो रति स्थायी वाच्य है, परंतु एक स्थिति ऐसी हो सकती है जब स्थायी बुद्धिस्थ रहकर वाक्यार्थ पूरा करे, जैसे दुष्यंत शकुन्तलाम अनिमेषम पश्यति। निर्निमेषम दुष्यंत शकुन्तलाम पश्यति। तर्हि अनेन वाक्येन प्रतीयते यत् दुष्यन्तस्य मनसि रति भावः अस्ति। यहाँ रति बुद्धिस्थ है और तात्पर्य वृत्ति से आकर वाक्यार्थ पूर्ण करती है। तर्हि अनेन प्रकारेण रति शब्दस्य उल्लेखः कर्तुम् अवसरः नास्ति, रति शब्दस्य उल्लेखः न भवेत् इति। वस्तुतः यथा मया पूर्वमपि कदापि उक्तम् आसीत् यत् पञ्चप्रकारकाः काव्यदोषाः भवन्ति, पदे, पदांशे, वाक्ये, अर्थे, रसे च। पदे पदांशे वाक्येऽर्थे संभवन्ति रसेऽपि च। तर्हि यदि वयं रसशब्दस्य रसस्य उल्लेखं यदि कुर्मः, अर्थात् अत्र शृङ्गाररसः अस्ति, तर्हि शृङ्गारः गतः। तथैव अत्र रतिः अस्ति इति यदि वयं कथयामः, तदा शृङ्गारः गतः। तस्य आवश्यकता न भवति। तर्हि अनेन प्रकारेण यथा
वाक्यार्थस्य ज्ञानं प्रकरणादिना जायते तथैव प्रकरणादिना अर्थात विभावादिना रसस्य प्रतीति जायते। अतएव रस शब्दस्य उल्लेखः यदि कुर्मः यत् शृङ्गार रसः अस्ति अथवा रति स्थायी भावः अस्ति तत्र स्वशब्द वाच्यता इति रसदोषः भवति, तर्हि सः उचितः न भवति। परन्तु विभावादिना विभावितः स्थायी भावः तत्र स्थायी भावस्य उल्लेखः न करणीयः, परन्तु विभावादिभिः भावितः स्थायी भावः एव रसत्वं प्राप्नोति। अत्र उच्यते यत् वाक्यार्थस्य ज्ञाने तात्पर्यया एव भविष्यति तत्र व्यञ्जनायाः का आवश्यकता। किमर्थं व्यञ्जना? व्यञ्जनां विनैव अस्य ज्ञानं भविष्यति इति धनञ्जयस्य मतमस्ति। अत एव व्यञ्जनवादिनां खण्डनं एषः करोति, ध्वनिवादिनाम् एषः खण्डनं करोति। भवतु। अधुना किञ्चित् भिन्नतया अत्र उक्तमस्ति, वाक्यार्थ या तात्पर्यार्थ से अभिप्राय है वह अर्थ जो व्यंजना की अपेक्षा नहीं रखता अपितु क्रियाकारक संबंध तात्पर्य वृत्ति से आता है। स्पष्टतया अत्र उक्तमस्ति यत् व्यञ्जनायाः आवश्यकता नास्ति, व्यञ्जना किमर्थम्? एका कारिका न्याय दर्शने अस्ति, वारं वारं स्मरणार्थं प्रयत्नं करोमि परन्तु न स्मर्यते। सान्निध्यतः सिद्धपदस्य विद्या इति अन्ते अस्ति। तर्हि सिद्धपदस्य ज्ञानेन वृद्धा शक्तिग्रहं व्याकरणोपमान कोशात् वाक्यात् व्यवहारतश्च। शक्तिग्रहं व्याकरणोपमान कोशात् वाक्यात् व्यवहारतश्च वाक्यस्य शेषात् विवृतिर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धा। शक्तिग्रहम् इत्यस्य स्मरणमेव न भवति स्म। तत्रापि एषः विषयः अस्ति यत् सान्निध्यतः सिद्धपदस्य वृद्धा। सिद्धपदस्य सान्निध्यतः अपि ज्ञानं भवितुमर्हति। शक्तिग्रहः अर्थात वाक्ये अर्थस्य ज्ञानं केन प्रकारेण भवति एतस्मिन् विषये तत्र उक्तमस्ति। शक्तिग्रहं व्याकरणोपमान कोशात् वाक्यात् व्यवहारतश्च इत्थम् अनेन प्रकारेण यदि किमपि तत्र स्यात् तेन वाक्यार्थस्य ज्ञानं भवितुम् अर्हति। भवतु। स्मरणे शक्तिग्रहम् इति पदं नागच्छति। अस्तु, धनिक कहना चाहते हैं कि रस व्यंग्यार्थ न होकर वाक्यार्थ यानी तात्पर्य बोधित अर्थ है। यहाँ यह ध्यान में रखना चाहिए कि कुमारिल मीमांसा की तात्पर्य वृत्ति क्रिया कारक संबंध रूप अन्वय मात्र का बोध कराती है। कुमारिल भट्ट प्रभाकर गुरुश्च अहं कदापि उक्तवान् आसम् यत् कुमारिल भट्टः यः अस्ति सः एव गुरुः, परन्तु प्रभाकरः शिष्यः, परन्तु एषः तस्य सिद्धान्तानां खण्डनं कृतवान्। अतएव कुमारिलः उक्तवान् यत् अधुना भवान् एव मम गुरुः भविष्यति, अतएव प्रभाकर गुरुः इति कथ्यते। गुरुमतं भाट्यमतं च। तर्हि कुमारिल भट्टः
किम कथयति कुमारी मीमांसा की तात्पर्य वृत्ति क्रिया कारक संबंध रूप अन्वय मात्र का बोध कराती है, जिससे वाक्यार्थ बोध होता है। इत्थम सह कुमारी भट्टा कथयति। परंतु उसी तात्पर्य वृत्ति से रस रूप अर्थ का बोध सुकर मानने वाले धनिक उसे व्यंजना का स्थानापन्न मानकर चलते हैं। अतएव सह कथयति यत् व्यंजनायाः आवश्यकता नास्ति, अनेनैव वाक्यार्थबोधः भविष्यति, तथैव रसप्रतीतिरपि भविष्यति। जब व्यंजना का कार्यभार तात्पर्य वृत्ति ले लेती है, तब नाम मात्र का विवाद बचता है, क्योंकि जो कार्य व्यंजना का है वही तात्पर्य मान लेने पर उतने ही भेदोपभेद भी करने। इत्थम अनेन प्रकारेण अत्र विवेचनमस्ति। अस्तु, अग्रे भवामः। अत्र गंभीर रूपेण रसतत्त्वस्य विवेचनमस्ति। अधुना एतस्मिन्नेव विषये अग्रे उक्तमस्ति। कारिकाद्वयं सहिवस्तः। रसः स एव स्वाद्यत्वात् रसिकस्यैव वर्तनात् नानुकार्यस्य वृत्तत्वात् काव्यस्यातत्परत्वतः। द्रष्टुः प्रतीतिर्व्रीडेर्स्या रागद्वेष प्रसंगतः लौकिकस्य स्वरमणी संयुक्तस्यैव दर्शनात्। अत्र अस्ति, अहं पश्यामि यत् शनैः शनैः जनाः गच्छन् सन्ति। अनेन प्रकारेण कथं भविष्यति? केवलं न सन्ति, न मध्ये तु अहमपि अस्मि। भवतु, पश्यामः, अन्यथा अयं कार्यक्रमः स्थगितः भविष्यति। यतोहि अहं तु श्रमं करोमि, परन्तु जनाः न भविष्यन्ति, तर्हि कथं भविष्यति? सर्वे विद्वांसः जाताः, अधुना आवश्यकता नास्ति। अस्तु, अग्रे अस्ति रसः स एव स्वाद्यत्वात् रसिकस्यैव वर्तनात् नानुकार्यस्य वृत्तत्वात् काव्यस्यातत्परत्वतः। रसः स एव रसः स्वाद्यत्वात् रसिकस्यैव वर्तनात्। रसः कथं स्वाद्यत्वं प्राप्नोति इत्यत्र उच्यते यत् रसिकस्यैव वर्तनात्। केवलं रसिकाः ये भवन्ति, सामाजिकाः सहृदयाः ये भवन्ति, ते एव रसस्य प्रतीतिं कुर्वन्ति। तर्हि केन कुर्वन्ति? एतस्मिन् विषये अग्रे अस्ति नानुकार्यस्य वृत्तत्वात् काव्यस्यातत्परत्वतः। एकः अत्र विषयः स्थापितः अस्ति यत् वयं नाटकं पश्यामः। चिन्तयतु यत् अभिज्ञानशाकुन्तलं नाटकं, तत्र दुष्यन्तः अस्ति, शकुन्तला अस्ति। द्वयोः रतिभावः प्रदर्श्यते। यः रङ्गमञ्चोपरि अभिनेता रूपेण भवति, नटः यः भवति, नटी वा या भवति, द्वावपि रङ्गमञ्चोपरि नाटकं स्थापयन्ति। तर्हि किं द्वयोः मध्ये यः रतिभावः तत्र प्रदर्श्यते, स एव भावः आस्वाद्यः भवति किम्? एषः प्रश्नः धनञ्जयः आनयति। पुनश्च कथयति नानुकार्यस्य वृत्तत्वात्।
काव्यस्यादत् परम्। यः अनुकार्यः अस्ति, यः अनुकरणं कृत्वा रङ्गमञ्चोपरि स्थापयति, तं दृष्ट्वा वयं तस्मिन् समये यत् जातमासीत् तस्य ज्ञानं कुर्मः निश्चयेन। परन्तु नटी मध्ये यः रतिभावः अस्ति, किं सः रतिभावः तत्र अस्ति? सः कथयति न। वस्तुतः ये रसिकाः भवन्ति ते यत् वर्णितं यत् नाटककाराः येन प्रकारेण विवेचनं कृतवन्तः सन्ति, वर्णनं कृतवन्तः सन्ति, तेनैव वयं तत्र रसं स्वीकुर्मः। तत्र नटनटी रूपेण द्वावपि यदा भवतः तयोः मध्ये रतिः न भवति। वस्तुतः रतेः उद्भूतिः रसिकेष्वेव सहृदयेष्वेव जायते। अत्र एकं सामान्यम् उदाहरणं दत्तमस्ति यत् द्रष्टुः प्रतीतिर्वीडेस्यारागत् लौकिकस्य स्वरमणी संयुक्तस्यैव दर्शनात्। अत्र उक्तमस्ति यत् चिन्तयतु यत् वयं कुत्रापि गच्छामः, तत्र यदि द्वयोः मध्ये यदि प्रेम भावः आगच्छति, तं यदि वयं पश्यामः, तेन किं रसस्य प्रतीतिः जायते? धनञ्जयः कथयति न। तर्हि तत्र द्वयोः मध्ये यः प्रेम व्यापारः प्रचलति, तं दृष्ट्वा अस्माकं मनसि कीदृशः भावः जायते? सः कथयति यत् रतिभावः तु नैव आगमिष्यति। तर्हि किं भविष्यति? तर्हि द्रष्टु प्रतीतिर्व्रीडेर्स्या रागद्वेषप्रसक्तः, अथवा व्रीडा लज्जा भविष्यति, ईर्ष्या भविष्यति, रागः भविष्यति, अथवा द्वेषः भविष्यति। ये यथा पश्यन्ति, यादृशाः ये जनाः भवन्ति, तेषां मनसि एते भावाः भवितुमर्हन्ति। कोऽपि एतादृशः भविष्यति यः लज्जाम् अनुभविष्यति, कोऽपि तेन ईर्ष्याभावेन युक्तः भविष्यति, कोऽपि अनुरागभावेन युक्तः भविष्यति, अथवा कोऽपि द्वेषभावनया अपि युक्तः भविष्यति। इत्थं लौकिकस्य स्वरमणी संयुक्तस्यैव दर्शनात् सः नायकः रमणी संयुक्तो भूत्वा यदा अस्माभिः दृश्यते, तत्र अस्माकं मनसि अथवा व्रीडा लज्जा भविष्यति, ईर्ष्या भविष्यति, रागः भविष्यति, अथवा द्वेषः भविष्यति। तथैव रंगमंचोपरि ये नटाः भवन्ति, तयोः मध्ये यः प्रदर्शितः भवति, तर्हि
तयोः मध्ये रसस्य प्रतीतिः न भवति। वस्तुतः रसिकाः ये भवन्ति, सहृदयाः ये भवन्ति, सामाजिकाः ये भवन्ति, ये दर्शकाः भवन्ति, तेषां मनसि एव रसस्य प्रतीतिः ध्यायते। नानुकार्यस्य वृत्तत्वात् अनुकार्यः अर्थात् नटाः ये भवन्ति, तेषाम् अनुकार्यद्वारा विभावादिकं भवति, परन्तु स्थायित्वं तत्र नास्ति। अनुकार्य अर्थात् नटैः यत् प्रतिपाद्यते ते विभावरूपेण निश्चयेन भवन्ति, परन्तु स्थायी भावरूपेण रसतां न प्राप्नुवन्ति। स्थायी भावः तु वस्तुतः भवति, यः सहृदयः भवति, सामाजिकः भवति, तस्य मनसि न भवति। कस्य रसप्रतीतिः भवति? यः सहृदयः भवति, सहृदये एव तु स्थायी भावः भवति। श्रृंगार नाम रति नामक स्थायी भावः ये सभा तत्र रंगशालायाम् उपविष्टाः सन्ति जनाः, ते स्थायी भावेन संयुक्ताः भवन्ति। अतएव स्थायी भाव संयुक्ताः ये सन्ति ते एव नटाः। येन अनुकरणादिकं कुर्वन्ति तेन वयं भाविता भूत्वा, अर्थात् सहृदया भाविता भूत्वा स्थायी भावेन रसत्वं प्राप्नुवन्ति। अतएव सहृदयेषु रसिकेषु स्थायित्वं विराजते। ये नटाः भविष्यन्ति, ते यदि इत्थं प्रदर्शयिष्यन्ति तदा तु तस्य ते लौकिकरूपेण भविष्यन्ति। अतएव लौकिकरूपेण यदा भविष्यन्ति तदा तु तत्र व्रीडा भविष्यति, ईर्ष्या भविष्यति, रागः भविष्यति अथवा द्वेषः भविष्यति। अनेन प्रकारेण धनञ्जयः स्वमतम् अत्र स्थापयति। इदं सर्वं धनञ्जय मतमस्ति। अस्तु, तत्र किम् उक्तमस्ति टीकायां? काव्य के अर्थ यानी तात्पर्य से उपप्लावित या उपस्थापित तथा रसिक में वर्तमान रत्यादि स्थायी भाव ही रस रूप में निर्दिष्ट किया जाता है, क्योंकि वह स्थायी स्वादनीयता को प्राप्त कराया जाता है। वही अतिशय आनंद रूप संवेदन है। तेन आनंद से प्रतीति जायते। वह रस रसिक में रहता है, क्योंकि वह वर्तमान रहता है। रसिकेषु एव स्थायी भाव विराजते। आज स्थायी भाव एव तु रसः जायते। अनुकार्य रामादि का स्थायी रस नहीं हो सकता, क्योंकि रामादि अतीत होते हैं, अतः उनका स्थायी भी वर्तमान न होकर अतीत हो जाएगा। पुनः लिखितमस्ति अभिव्यक्तिवादी अर्थात मीमांसका नहीं, अभिव्यक्तिवादी ना तो ये अभिनव गुप्ता अभिव्यक्तिवादी सहृदय में वासना रूप से स्थित स्थायी भाव की व्यंजना मानता है, चित्त में सत्तावान होता है। अत्र अभिव्यंजनावादे अर्थात अभिनव गुप्ता अभिव्यक्तिवाद द्वारा रसस्य प्रतीतिं भवति इति यथा कथयति, तत्र व्यंजनावृत्ति आवश्यकी अस्ति। व्यंजनावृत्ति द्वारा एव, यतो हि तत्र उच्यते रसः अभिव्यज्यते। अभिनव गुप्तादयः अथवा मम्मटादयः ध्वनिकाराः ये सन्ति तेऽपि एते सर्वे किं कथयन्ति यत्
रस अभिव्यज्यते, रस अभिव्यक्तः भवति। तर्हि अभिव्यक्तिवादे किम् अस्ति, यत् वासना रूप से स्थित स्थायी भाव की व्यंजना मानता है, जो स्थायी पहले से चित्त में सत्तावान होता है। वासना रूपेण यस्या स्थिति अस्माकं चेतसी विराजते, स एव भाव व्यंजनया रसत्वं प्राप्यते। अयं सिद्धान्तः अभिव्यक्तिवादस्य अस्ति। विभावादि से व्यक्त होकर वह स्वाद में उतरता और रस नाम पाता है, इससे पूर्व अव्यक्त रहता है। जैसे अंधकार में सत्तावान घट अव्यक्त रहता है और प्रदीप से व्यक्त होकर अनुभव में आता है, उसी प्रकार चित्त में सदा सत्ता रखने वाला वासनात्मक स्थायी भाव विभावादि से व्यक्त होकर ही रस रूप से अनुभाव्य बनता है। अयम सिद्धांत अभिनवगुप्तस्य अस्ति। वासना वैयक्तिक नहीं होती, वह तो व्यापक तत्व है। तत्र शकुन्तलायाः वर्णनम् अस्ति, मानुषीषु कथं वा स्यादस्य रूपस्य संभवः न प्रभातरलं ज्योति रुदेति वसुधातलात्। अत्र शकुन्तलायाः यत् वर्णनम् अस्ति, तत्र शकुन्तलायाः यत् सौन्दर्यस्य वर्णनम् अस्ति, तत् सौन्दर्यं व्यापक रूपेण अस्ति। तत्र कापि एका रमणी अस्ति या इत्थं सौन्दर्यमयी अस्ति, यदि इत्थं मनसि भविष्यति तदा रसस्य प्रतीतिः न भविष्यति। तस्मिन् समये सा सौन्दर्यमूर्तेः रूपमस्ति, अतएव तत्र शृङ्गाररसस्य प्रतीतिः भवति, यत् यः शृङ्गाररसः व्यापकः अस्ति, सर्वेषां हृदि स्थायी रूपेण सह विराजते। वासना वैयक्तिक नहीं होती, वह तो व्यापक तत्व है, अतः उसमें स्वकीयता या परकीयता के भाव का उदय ही नहीं होता। यही ध्वनि मत का सार है, जिसे ग्रंथकार ने उपेक्षित कर अपने मत की नींव रखी है। परंतु ऐसा धनंजय इदम न स्वीकरोति। ध्वनि मतानुसारं रसः किं भवति, अत्र लिखितमस्ति, वीत विघ्न प्रतिग्राहको रसः। लौकिकता का आ जाना विघ्न है, जो व्यक्त माने या भावित दोनों के साथ संभव है, और उस विघ्न से युक्त होकर ही रस का आस्वाद किया जा सकता है। अर्थात तत्र मानुषेषु कथं वा स्यात् अस्य रूपस्य संभवः इत्यत्र व्यष्टिभूतं सौन्दर्यं नास्ति, अपि तु समष्टिभूतं सौन्दर्यम् अस्ति। अनेनैव तत्र रसस्य प्रतीतिः भवति इति अभिव्यक्तिवादिनः कथयन्ति। वस्तुतः तेषां मतमेव मान्यं मतमस्ति। अधुना सर्वेपि तमेव स्वीकुर्वन्ति, यत् अभिनवगुप्तः यथा उक्तवान् अस्ति स एव भावः स्वीकार्यः अस्ति। परन्तु धनञ्जयः इत्थं न कथयति। धनञ्जयः कथयति यत् व्यञ्जनाय आवश्यकता नास्ति, वाक्यार्थद्वारा एव तात्पर्यस्य प्रतीतिः भविष्यति, तात्पर्यद्वारा रसस्य प्रतीतिः भविष्यति। अतएव अनुकारी ये नटादि ते विभावानां स्थापनं कुर्वन्ति, अतै विभावै भावितो भूत्वा सहृदयेषु यः स्थायी भावः भवति स
स एव स्थायी भाव रसत्वं प्राप्नोति। अतएव धनंजय कथयति यत् रसिकेष्वेव रसत्वस्य प्रतीतिः भवति। अस्तु, एतावदेव अधुना, अग्रे पुनः। परन्तु एषः विषयः किञ्चित् विवेच्य अस्ति। केन प्रकारेण धनञ्जयः किम् अस्यैव प्रतिपादनम् अभवत्। भवतु प्रश्नाः यदि स्युः। महोदय, स्थायी भावः सहृदय रसिका एव भवति। सहृदय रसिका के भवन्ति? ये सहृदया भवन्ति, ये रसिका भवन्ति, तेषां हृदये एव भवति। यदि नटाः ये सन्ति ते तु प्रदर्शनं कुर्वन्ति, परन्तु ते प्रदर्शनम् इत्थं कुर्वन्ति येन अस्माकं मनसि यः स्थायी भावरूपेण अस्ति सः स्थायी भाव एव रसरूपेण परिवर्तितो भवति इति धनञ्जयस्य मतमस्ति। अस्तु, किन्तु नटे स्थायी भाव सात्विक अभिनये आवश्यकता नास्ति। तत्र ते यत् अभिनयं कुर्वन्ति तत्र स्थायित्वं नास्ति। कथयति यत् तत्र नटेषु यः अभिनयः अस्ति सः सात्विकाभिनयः भवेत्, परन्तु ते अभिनयाः विभावादिरूपेण भवन्ति। विभावानुभाव व्यभिचारी संयोगात् रसनिष्पत्तिः न भवति। तर्हि विभावादिना व्यक्तो भूत्वा स्थायी भाव, अस्थायी भावः कुत्र भवति? सः कथयति यत् स्थायी भाव, सः कथयति इदमेव निश्चितमस्ति यत् स्थायी भावः तु सहृदयस्वेव भवति। तर्हि एव सहृदयाः ये भवन्ति ते रसस्य आस्वादनं कुर्वन्ति। इदमेव। तो सर्वे दर्शकाः सहृदयाः न भवितुं शक्नुवन्ति। न भवन्ति। सर्वे दर्शकाः सहृदयाः कुत्र भवन्ति? तत्रैव कोऽपि कथयति यत् अरे पश्यतु कथं शृङ्गाररसः अत्र। अहं कथया उक्तवान् आसं यत् तदा शृङ्गाररसः गतः। तस्मिन् समये यदि करुणरसः आगच्छति, करुणरसे आगते यदि कोऽपि हास्यं करोति तस्य नेत्रतः अश्रुबिन्दवः न पतन्ति, तर्हि सः सहृदयः नास्ति। अहं दृष्टवान् आसं। मम गुरुः अत्रैव रांची संस्कृत महाविद्यालये अत्र आसीत् रङ्गेश्वरनाथ मिश्र महोदयः। सः यदा गीतगोविन्दस्य गायनं जायते स्म तस्य नेत्रतः अविरलधारा प्रवहति स्म। नटस्य कारणात् एव न अपि भवति, नटस्य अभिनयस्य कारणात् एव भवति। यदि अभिनयं न सम्यक् भवति तर्हि कथं सहृदयः रसिका? सम्यक् न भविष्यति, तदा रसः सम्यक् न, स्थायी भावः रसतां न प्राप्स्यति। परन्तु अत्र उच्यते यत् नटैः यः अभिनयः क्रियते सः अभिनयः विभावः अस्ति, स्थायी भावः नास्ति। स्थायी भावः वस्तुतः भवति सहृदयेष्वेव। तर्हि अत्र प्रश्नः एषः अपि आगतः अस्ति किम् अमिकार्ये ये नटाः भवन्ति तेषां स्थायी भावः तेषां मनसि न भवति। तत्र कथ्यते यत् यदि तेषां मनसि यदि तस्मिन् समये स्थायी भावः भविष्यति तदा ते अभिनयं सम्यक् रूपेण न करिष्यन्ति। तेषाम् अभिनयः विभावरूपेण भवेत्, स्थायी भावरूपेण न भवेत्।
अस्तु अस्तु यदि नटः सम्यक् अभिनयं न करोति तर्हि तु सहृदय रसिका किं कुर्वन्ति? रसत्वं न प्राप्स्यन्ति। तेषां यदि उत्कृष्टता अपि उत्कृष्टा भवेत् तथापि तेषाम् अभिनयः विभावः अस्तु अस्तु स्थायी भावः अस्तु बहुत सम्यक् निवेदनमस्ति अस्मिन् विषये मनसि उद्वेलनं भवेत् अहं तु यथा चिन्तयामि यत् नटे अपि स्थायी भावः भवति और विभाव नटे स्थायी भाव न भविष्यति भवतु नाम परन्तु तस्य प्रदर्शनं यदि भविष्यति तर्हि न भविष्यति। नटानाम् अभिनयः यः भवति सा वस्तुतः विभावरूपेण एव भवति येन अस्माकं मनसि यः स्थायी भावः अस्ति अर्थात् सहृदयानां मनसि यः स्थायी भावः अस्ति सा भवति। अस्तु अस्तु सम्यक् विवेचनम् अस्ति। अत्र विवेचनं किञ्चित् महत्वपूर्णमस्ति। अन्य कोऽपि सुनील कुमार कश्यप उत्तमं विवेचनम् उत्तमम् आसीत् अद्यतन। इदं तु विवेचनं संख्या परन्तु संख्या क्षीयमाणा अस्ति अत एव संख्या एव क्षीयमाणः कथं नहि दशतः यदि जनाः न्यूनाः भविष्यन्ति तदा अहं न स्वीकरिष्यामि। भवतु पुनश्च श्वः पर्यन्तं तु मम अस्ति 24तः 26 पर्यन्तं मम वर्गः एषः न भविष्यति यतोहि 24 दिनाङ्के 26 दिनाङ्के च पटना विश्वविद्यालये मम अस्ति PhD कोर्स् वर्ग व्याख्यानद्वयम् अर्थात् 4 व्याख्यानानि सन्ति दिनद्वये पुनश्च 25 नवनालन्दा महाविहारे अस्ति। प्राप्नुमः वयं तर्हि भवन्तः यदि कथयिष्यन्ति एषः यदि पप्पु कुमारः लिङ्क् वयमपि इच्छामः। आं महोदय तत्र साहित्यशास्त्रसमूहे पप्पु महोदय प्रेषयिष्यति। तत्र 12,100 जनाः सन्ति पूर्वतः एव 112 लोक हैं। उत्तमं महोदयः तर्हि किं कुर्मः यद् अस्मिन् वर्गे ये नित्यरूपेण प्रतिदिनं भवामः तेषां कृते एव नित्यं पृथक् पृथक् वाट्सप् मध्ये भवेत्। सर आज झारखंड के शिक्षकों का 10,000 शिक्षक ऑनलाइन थे एक से 2 बजे के बीच में। आज मैंने पहली बार इतने लोग 10,000 इसी तरह से जूम ऐप के द्वारा शिक्षा सचिव और शिक्षा का जो आज का कार्यक्रम उसमें हम लोग थे। मैंने बहुत गजब का कार्यक्रम हो 10,000 लोग जुड़े हुए थे। 10,000 शिक्षा व्यवस्था कृते
हाँ वदतु महोदय वदतु। शिक्षा की जो व्यवस्था है कैसे और शिक्षण क्षेत्र को प्राइमरी, हाई स्कूल और उच्च माध्यमिक को कैसे ठीक किया जा सकता है, इसी पर पूरे पूरे शिक्षक समूह 10,000 से अधिक कह रहा था, तो उसमें अगर निकल जाता उसमें कोई घूस नहीं पाते। आज की बात बता रहे हैं, हम उसमें जुड़े हुए थे। परन्तु मम पुत्री अस्ति जया, सा तु न इत्थम् उक्तवती आसीत्। तस्याः ज्ञाने एषः विषयः नासीत्। भवतु। अच्छा अच्छा अच्छा, एबीआरपी और डीओएस के माध्यम से था, मैंने बहुत गजब लगा। न प्राय महोदय किमस्ति, उमाशंकर सिंह महोदय आसन् परियोजना निदेशकः, ते एतादृशी ऑनलाइन प्रक्रिया ते सञ्चालनं कृतवन्तः। अधुना पर्यन्तमपि चलति DG7 इति कृत्वा ऑनलाइन सर्वकारी विद्यालये अपि पाठनं भवति। तस्मिन् विषये समीक्षणम् आसीत् कि कथम् इतोपि उत्तमं भवेत् इति एव चिन्तनम् आसीत्। नहीं, तत्र तु CBSE इत्यस्य अहमपि केवलं सर्वकारी विद्यालय से, सर्वकारी, हाँ सर्वकारी विद्यालय से। येषां पार्श्वे कंप्यूटर नास्ति, येषां पार्श्वे ये मोबाइल तथा नास्ति, ते कथं करिष्यन्ति? अस्माकं देशः यः अस्ति सः तु तथा उत्कृष्टः नास्ति यत् सर्वेषां हस्ते स्मार्ट फोन भवेत्। तादृशी महोदय तादृशी एव चिन्तनम् आसीत् कि तेन पार्श्वे कथं गच्छामः वयं, केन माध्यमेन तं योजनं वयं कुर्मः। कारणमस्ति अस्माकं ये सर्वकारी विद्यालये पठन्ति ते 40% एव विभाविकाः संयुक्ताः सन्ति, 60% जनाः न सन्ति। अतः एव समस्या अस्ति कि केन माध्यमेन तान् अपि पाठयामः। यथा चिन्तनं चलति, यथा भवतः मोहल्लायां कोऽपि अस्ति शिक्षकाः, ये छात्राः सन्ति तान् योजयित्वा पाठयितुं शक्नोति, बहु अनुकूल अस्ति। आमाम्। अन्य शिक्षका द्वारा कार्यं कथं कुर्वन्ति इति विस्तारपूर्वकं चर्चाम् आसीत्। नहीं, तत्र ऐसा ही तत्र तु वयं चत्वारः वक्तारः सन्ति। गोपबन्धु मिश्रा अस्ति, पुनः राजीव रंजन सिंह अस्ति, शिव प्रकाश पांडेय। तो वयं भविष्यामः, लिंक प्रेषयन्तु, वयं श्रोता भविष्यामः। तत्र तु 11 वादनतः सम्भवतः अस्ति। अहं प्रेषयिष्यामि, तस्य तु प्रेषयिष्यामि, परन्तु तस्मिन् विषये तत्र PhD कोर्स वर्क इत्यस्य अस्ति। कथं PhD कोर्स वर्क इत्यत्र केन प्रकारेण किं भवति शोधकार्यम् इत्यादिकं। यथा मम विषयः अस्ति मीनिंग ऑफ रिसर्च। द्वितीय विषयः मया दत्तः अस्ति एकमस्ति हाइपोथेसिस, एकमस्ति सर्वे ऑफ लिटरेचर, पुनः सिनॉप्सिस। तर्हि एते 4 विषयाः दत्ताः सन्ति। तर्हि एतेषाम् आवश्यकता नास्ति, अत एव भवतु नास्ति। भवतु, पुनः श्वः मिलामः। अप्पु। आं महोदय, शान्तिमन्त्रं करोमि इदानीं। ताः महोदयाः न सन्ति इदानीम्, अतः करोमि अहमेव। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमो नमः। प्रणमामि महोदय। प्रणमामि आचार्य। नमांसि गुरुभ्यः। प्रणमामि आचार्य।
कथमस्ति पप्पू जी? अरे भवान् बहु दिसमवसि भो किमस्ति? अत्र तु अन्धकारमयम् अस्मि, अन्धकारमये अस्मि। अरे मम प्रकाशः गमिष्यति चेत् उजाला भविष्यति। भवतः चिबुकं दृष्ट्वा अहं चिन्तयामि यत् भवान् तु सलूजावत् अभवत्। सलूजा एकः अस्ति न ओ विद्वान् टाटा संस्कृत। सलूजा गोल्ड। ध्वनिः नागच्छति भवतः। ओ मम म्यूट् आसीत् भो। सलूजा गोल्ड वदन् अस्मि। सलूजा गोल्ड अस्ति वा? अत्र बहु वृष्टिः भवति इदानीं। किम्? ओ वृष्टिः चलन् अस्ति किं तत्र? आमामाम् पूर्णतया वृष्टिः एव। आम् तर्हि बहु हसति किं? बहु हसति। अरे मुखं न दृश्यते महोदय, मुखं न दृश्यते। मुखं दृश्यते वा? किञ्चित् आम् इदानीं दृश्यते। इदानीं पश्यामि। ओ पठन्ती अस्ति वा? आमामां नमः नमः नमः। तत्रापि सा पाठयति अस्ति। ऑनलाइन माध्यमेन? हाँ? आम्। ओ अस्तु तर्हि सम्यक् अस्ति। भवतः दाढी मोज दृष्ट्वा चिन्तया। अरे बहु सम्यक् भवति। भवान् अपि कारयतु स्वमुखे। अरे इज्जत् तत्र इज्जत् भवति इज्जत्। हरि ओम नमो नमः भ्राता नमो नमः। आमामां नमः नमः। भवान् पप्पू भ्राता अस्ति वा? अहं चिन्तितवती अन्यः कोऽपि अस्ति। यथा चिन्तयति भवती तथा एव अस्मि। सा अन्यः आसीत्, इदानीम् अन्यो अस्मि अहम्। अस्तु परमानंद महोदयः। आम्। तर्हि सर्वं कुशलम्? आम् कुशलम्। रावी नद्येः प्राचीन नाम किम् अस्ति? रावी नद्याः प्राचीन नाम परुष्णी। न स्मर्यते इदानीम्। आम्। कदा भवान् चिबुक वर्धितवान्? होलीनन्तरम् अहं किमपि न कृतवान्। यथा अस्ति तथा अस्ति। तो मार्च तः एव? आमामां मार्च मासानन्तरं यथा वर्धयते तथा एव अस्ति इदानीम् अधुना पर्यन्तम्। लॉकडाउन मध्ये अहं किम् अस्मि न, लॉकडाउन मध्ये अहं स्वतन्त्रं कृतवान् अस्मि पूर्णं। यत् इतोपि यदा पर्यन्तं वर्धयितुम् इच्छन्ति भवन्तः वर्धयन्तु। अतः ईदृशी स्थितिः जाता। झोटा भी बड़ा आमां सर्वम् अस्ति। झोटा झोटी बाल। अस्तु महोदय। तर्हि अस्तु। आमाम् इदानीम् अत्रैव एकः महाशयः अस्ति। तत्र न अत्र अस्ति। गृहे अस्ति वा जानी वा? प्रकोष्ठे अस्मि। नमस्कार महोदय। प्रकोष्ठे अस्मि। नमो नमः। नमो नमः नमो नमः। कथमस्ति? सम्यक् अस्मि। अस्तु
हजारीबागे अस्ति न हाँ हजारीबागे सन्ति किम् आं हजारीबागे इदानीमस्मि। मम प्रकोष्ठे पदार्पणं जातं महोदयस्य, अतः अत्र विराजमानाः सन्ति। अस्तु, अहं जानामि यत् भवतां चित्रं कथम् अर्धमेव आगच्छति, किन्तु अरे दादा पूर्णम् आगच्छतु उपविशन्तः अस्मि। न उपविशन्तः तर्हि किम् अस्ति न, अत्र एवं न अस्ति चेत् अस्तु। अस्तु आम् इत्थमेव प्रसन्नाः भवतु सर्वदा। आमाम् अस्तु, कर्तनं करोमि इदानीम्। आम् आम् नमो नमः। आम् नमः नमः, नमो नमः। ऑटोमेटिक सेव ना